अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मालदीव देशस्य यात्रां करोति। राष्ट्रपतिना मोइज़ू इत्येतेन समं सम्मिल्य अनेकेषु सन्धिपत्रेषु हस्ताक्षरणं सम्भवम्। मालदीव देशस्य स्वतन्त्रता समारोहे मुख्यातिथित्वेन अपि उपस्थितः स्यात् प्रधानमन्त्री मोदी। वाणिज्यिककरम् अल्पं कर्तुम् अथ वृत्त्यवसर सर्जन भावनया भारत ब्रिटेन देशयोः मध्ये सञ्जातः ऐतिहासिकः मुक्त व्यापारगतः सन्धिः। प्रधानमन्त्री मोदी उक्तवान्, समन्वित समृद्धेः अवसरः एषः। तावत् ब्रिटेन देशस्य प्रधानमन्त्री सन्धिमाध्यमेन देशयोः लाभं भविष्यति इति प्रतिपादितवान्। अन्ताराष्ट्रीय प्रतिबन्धस्य तर्जनावधौ ईरान यूरोपीय शक्तीनां मध्ये इस्ताम्बुल नगरे परमाणु वार्ता अद्य। उपविदेश मन्त्रिस्तरे समाचर्येत चर्चा। लोकसभायाम् अद्य मर्चेंट शिपिंग बिल इत्येतत् अथ गोवा विधानसभायाम् अनुसूचित जनजाति वर्ग आरक्षण प्रदानपरे विधेयके चर्चा सम्भवा। राज्यसभायां तावत् सामुद्रिक वस्तु परिवहन तटीय नौवहन विधेयकयोः अभ्युपगमनार्थं प्रयासः। अन्ते तावत् महिला शत्रुञ्जय प्रतियोगितायां भारतं प्रथमं विश्वचषकं जेतुं सन्नद्धम्। श्वः कोनेरू हम्पी दिव्या देशमुख इत्येतयोः मिथः क्रीडिता स्यात् निर्णायिका स्पर्धा। इदानीं वार्ताः विस्तरेण। द्विदिवसीयायाः ब्रिटेन देशस्य स्वयात्रायाः परं प्रधानमन्त्री नरेन्द्र मोदी मालदीव देशस्य यात्राम् अद्य करोति। अद्य असौ राष्ट्रपतिना मोइज़ू इत्येतेन समं सम्मिल्य द्विपक्षस्तरीयाः वार्ताः कुर्यात्। ततः द्वयोः देशयोः मध्ये अनेकेषु सन्धिपत्रेषु हस्ताक्षरणमपि जायेत। ध्यानास्पदमस्ति यत् मालदीव देशस्य स्वतन्त्रता समारोहे प्रधानमन्त्री नरेन्द्र मोदी मुख्यातिथित्वेन अपि उपस्थितः स्यात्। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य ब्रिटेन देशस्य यात्रावधौ द्विपक्षीयं सहयोगम् अग्रे प्रापयितुं भारत ब्रिटेन देशाभ्यां व्यापारार्थिक व्यापार सन्धिपत्रेषु हस्ताक्षरं कृतम्। एषः द्विपक्षीयार्थिक व्यापार सहयोग दिशि एकः ऐतिहासिकः पदक्रमः अस्ति। एतेन सन्धिगतेन पदक्रमेण उभयोः देशयोः मध्ये आर्थिक विकासस्य नूतनाः अवसराः सर्जिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी लण्डन् नगरे ब्रिटेन देशस्य प्रधानमन्त्रिणं कीर् स्टार्मर् इत्येतं मिलितवान्। एतत् मेलनदिनं प्रधानमन्त्री द्विपक्षीय सम्बन्धेषु ऐतिहासिकदिनत्वेन प्रतिपादितवान्। अथ सविश्वासम् उक्तवान् यत् देशद्वयम् अपि विभिन्नेषु क्षेत्रेषु परस्परं सहयोगं करिष्यति। इस समझौते के साथ ही डबल कंट्रीब्यूशन कन्वेंशन पर भी सहमति बनी है। इससे दोनों के सर्विस सेक्टर, विशेषकर टेक्नोलॉजी और फाइनेंस के उसको एक नई ऊर्जा मिलेगी। ईज ऑफ डूइंग बिजनेस को गति मिलेगी। कॉस्ट ऑफ डूइंग बिजनेस घटेगा और कॉन्फिडेंस ऑफ डूइंग बिजनेस बढ़ेगा। साथ ही यूके की अर्थव्यवस्था को भारतीय स्किल टैलेंट मिलेगा। इन समझौतों से दोनों देशों में निवेश बढ़ेगा और रोजगार के नए अवसर बनेंगे। इतना ही नहीं, दो लोकतांत्रिक देशों और विश्व की दो बड़ी इकोनॉमीज के बीच हुए यह समझौते वैश्विक स्थिरता और समृद्धि को भी बल देंगे। तत्रैव ब्रिटेन देशस्य प्रधानमन्त्री कीर् स्टार्मर् इत्येषः व्यापकार्थिक व्यापार सन्धि एषः द्वयोः देशयोः हितार्थं कथितवान्। ब्रिटेन देशस्य प्रधानमन्त्री एतं व्यापकार्थिक व्यापार सन्धिं ब्रिटेन देशस्य यूरोपीय संघात् पृथक्करणात् परं सर्वाधिकम् उल्लेखनीयं सन्धिं प्रतिपादितवान्। This is the biggest and most economically significant trade deal that the UK has made since leaving the EU.
thank you, Prime Minister, for your leadership and for your pragmatism. And I'd like to thank everybody who's worked so hard to get this deal over the line. तत्रैव प्रधानमंत्री नरेंद्र मोदी लंडन नगरे भारतीय समुदायेन संबद्धां भारतीय समुदायेन संचालितां च एकां प्रदर्शनीमपि अवलोकितवान्। अत्रान्तरे प्रधानमन्त्रिणा समं तदीयः ब्रिटेन देशस्य समकक्षः अपि उपस्थितः आसीत्। अत्रान्तरे प्रधानमन्त्री नरेंद्र मोदी इंग्लिश प्रीमियर लीग इत्येतस्याः प्रतियोगितायाः चषकरूपं पुरस्कारविशेषमपि अवलोकितवान्। ततः परं प्रधानमन्त्री नरेंद्र मोदी ब्रिटेन देशस्य प्रधानमन्त्रिणा समं बकिंघम शायर स्ट्रीट क्रिकेट हब इत्येतस्य सदस्यान् अपि मिलितवान्। राष्ट्रपति भवने आयोजितस्य आर्टिस्ट इन रेसिडेंस इत्येतस्य कार्यक्रमस्य अन्तर्गतं कलाकाराणाम् एकः समूहः गतदिने राष्ट्रपतिपदासीनां द्रौपदी मुर्मू वर्यां मिलितवान्। अत्रान्तरे राष्ट्रपतिवर्या कलाकारैः राष्ट्रपतिभवने प्रवासावधौ रचिताः चित्रकलाः अवलोक्य कलाकाराणाम् अनुभवान् ज्ञातवती। भारतस्य महत्वपूर्ण पारस्परिक रचनात्मक चित्रकलायाः प्रशंसां कुर्वती राष्ट्रपतिवर्या कलाकारैः स्मृतिचिह्नमपि प्रदत्तवती। संसदः प्रावृट् सत्रक्रमे लोकसभायाम् अद्य मर्चेंट शिपिंग बिल इत्येतस्मिन् अथ गोवा विधानसभायाम् अनुसूचित जनजाति वर्गारक्षण प्रदानपरे विधेयके चर्चा सम्भवति। अपरत्र राज्यसभायां तावत् सामुद्रिक वस्तु परिवहन विधेयकस्य अथ तटीय नौवहन विधेयकस्य अभ्युपगमनार्थं प्रयासः करिष्यते। राष्ट्रीय स्वयंसेवक संघस्य RSS इत्येतस्य प्रमुखः मोहन भागवतः गतदिने दिल्लीस्थिते हरियाणा भवने भूयोपि 70+ इस्लाम मतावलम्बिभिः धर्मगुरुभिः बुद्धिजीविभिः च समं मेलनं कृतवान्। इस्लाम मतावलम्बी विद्वान् जुबैर गोपालनी इत्येषः उक्तवान् यत् उपवेशने धर्मगत भ्रातृत्वभाव संवर्धने अथ भ्रान्त्यपाकरण विषये अपि चर्चा समाचरिता। जुबैर गोपालनी इत्येषः एतदपि कथितवान् यत् वयं धर्मगत भ्रान्ति विषयमपाकृत्य सम्मिल्य च देशम् उन्नतिमार्गं प्रति नेष्यामः। मीटिंग में प्यार मोहब्बत की बात हुई है, जो गलतफहमियां थी उस पर डिस्कशन हुआ है और इरादा ऐसा है कि गलतफहमियां दूर होंगी, साथ मिलकर बैठेंगे, चलेंगे, देश को आगे बढ़ाएंगे। केन्द्रीय सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्येषः लोकसभायाम् अचिरादेव प्रतिपादितवान् यत् प्रशासनेन सर्वेषु अपि राज्येषु आकाशवाण्याः दूरदर्शन केन्द्राणाम् आधुनिकीकरणार्थं विस्तारार्थं च महत्वपूर्णाः पदक्रमाः उत्थापिताः सन्ति। केन्द्रीय क्षेत्र योजनायाः प्रसारणावसंरचनायाः अथ नेटवर्क इत्येतस्य विकासस्य अन्तर्गतम् एतेषां केन्द्राणां विकासः जायमानः अस्ति। एषा विकास योजना 6 वर्षेषु एव सम्पूरिता स्यात्। तदर्थं प्रशासनेन आहत्य भूयोपि 2.5 कोटि राशिः अपि अभिस्वीकृतः अस्ति। एतस्याः योजनायाः मुख्यमुद्देश्यं प्रसारणोपकरणानाम् आंकिकीकरणम्, आधुनिकीकरणं, पुरातनप्रणालीनां प्रतिस्थापनादिकं कार्यजातम् अस्ति। तावत् डॉक्टर एल मुरुगन इत्येषः इतोपि कथितवान् यत् बिहार राज्ये अपि प्रसारणावसंरचनायाः आधुनिकीकरणार्थं प्रशासनेन विभिन्नाः परियोजनाः अभिस्वीकृताः सन्ति। पूर्वं देशस्य वाणिज्यस्य उद्योगस्य च समृद्धकेन्द्रत्वेन गण्यते स्म पश्चिमबङ्गालराज्यं, परम् अधुना उद्योगदृष्ट्या पश्चवर्तीभूतमस्ति एतत्। पश्चिमबङ्गालराज्यस्य दुर्गतिम् ईदृशीं दृष्ट्वा सहस्रशः समवायाः स्वस्वकार्यालयादिकम् अन्यराज्येषु स्थानान्तरितवन्तः। विगत 14 वर्षेषु राज्यात् प्रायः 67 संख्याकाः समवायाः बहिर्गतवन्तः। एतं विषयमाधृत्य तावत् पश्चिमबङ्गालराज्यस्य ममता बैनर्जी नेतृत्वयुते प्रशासने अनारतं प्रश्नचिह्नम् अंक्यते, यतः टीएमसी इत्येतेन दलेन राज्ये 11-2000 वर्षे एव शासनं प्राप्तमस्ति। एवं पश्चिमबङ्गालराज्यात् अनेक समवायानां पलायनं जातमस्ति इत्येवम् उत्तरं राज्यसभायां प्रश्नस्य एकस्य लिखितरूपेण प्रादीयत। भाजपा दलीयः नेता अमित मालवीयः एतं विषयम् अभिलक्ष्य पश्चिमबङ्गाल प्रशासनम् अधिक्षिप्तवान्।
तेन सामाजिकान्तर्जालपटले एक्स इत्यत्र लिखितं यत् पश्चिमबङ्गालप्रशासनस्य नीतिगतनिष्क्रियतायाः, भ्रष्टाचारस्य, औद्योगिकदूरदर्शितायाः अभावस्य किं वा अस्थिरप्रशासनस्य च कारणेभ्यः एवं दुःस्थितिः जाता। तेन उक्तं यत् पश्चिमबङ्गालराज्ये औद्योगिकप्रतिष्ठानानि पिहितानि भवन्ति, वृत्त्यवसराः समाप्यमानाः जायन्ते, अतः युवानः अन्यान् अवसरान् अन्वेष्टुं राज्यात् पलायनार्थं बाधिताः भवन्ति इति। विश्व हिंदू परिषदः केन्द्रीयः संयुक्त महामन्त्री डॉक्टर सुरेन्द्र जैन इत्यसौ उक्तवान् यत् छांगुड़ प्रकरणस्य अनन्तरं आगरा वास्तव्यस्य अब्दुल रहमान इत्येतस्य निगडनक्रमे सप्रमाणं सिद्धं यत् कथं धर्मान्तरणजालं सम्पूर्णे अपि देशे प्रसार्यमाणम् अस्ति। असौ आश्चर्यम् अभिव्यक्तवान् यत् येषु राज्येषु धर्मान्तरणविरोधि विधेयः प्रवर्तिताः तेषु राज्येषु अपि भृशं धर्मान्तरणं जायमानमस्ति। सूच्यते यत् अब्दुल रहमान इत्येतं निकषा या हि कन्या अधिकृता सा हि खलु हरियाणा राज्यस्य रोहतक वास्तव्या अस्ति, यत्र धर्मान्तरणविरोधि विधेः प्रवर्तनं तु जातं, परं तस्य अनुपालनं नैव विधीयमानमस्ति। अवधेयं यत् धर्मान्तरणप्रकरणे साम्प्रतं यावत् येषां राज्यानां विषये धर्मान्तरणसूचना सम्प्राप्ता तेषु ओडिशा, हरियाणोत्तराखण्ड, गुजरात राज्येषु धर्मान्तरणविरोधि विधिः पूर्वमेव प्रवर्तितः अस्ति। अन्ताराष्ट्रीय प्रतिबन्धस्य तर्जनावधौ ईरान यूरोपीय शक्तीनां मध्ये तुर्कीय देशस्य इस्ताम्बुल नगरे परमाणुवार्ता अद्य अनुष्ठिता स्यात्। ईरान, ब्रिटेन, फ्रांस, जर्मनी इत्येतेषां देशानां मध्ये उपविदेशमन्त्रिस्तरे चर्चा समाचर्येत। क्रीडावार्तायां तावत् महिला शत्रुञ्जय प्रतियोगितायां भारतं प्रथमं विश्वचषकं जेतुं सन्नद्धमस्ति। श्वः कोनेरु हम्पी दिव्या देशमुख इत्येतयोः मिथः क्रीडिता निर्णायिका स्पर्धा स्यात्। ह्यः उपान्त्यचक्रे कोनेरु हम्पी इत्येतया चीनदेशस्य क्रीडिका पराजिता, अथ तया स्वप्रवेशः निर्णायकद्वन्द्वे सुनिश्चितः। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।